मुदा सुरौगैस्तमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूकलेलगन् अदूरतो द्वौ ककुबा उदैक्षताः कुबेरसूनुर्नलकूबराभिधः परो मणिग्रीव इति प्रतां गतः महेशसेवादिगतः श्रियोन्मदौ चिरं किल त्वद्विमुखावकेलतां सुरापगायां किल दौ मदोत्कटौ सुरापगायत् बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदैकप्रवणो निरीक्षत भियाप्रियालोकम् उपातवाससं पुरो निरीक्षापि मदान्तचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवाम् अवाप्तौ ककुभात्मतां चिरं हरिं निरीक्षातपदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहां गतौ व्रजान्ते ककुभौ बभूवतुः अदन्द्रमिन्द्रद्रुयुकं तदाविधं समेयुषामन्तरगामिना त्वया तिरायितो लूकलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिषागिद्वितयं यथा त्वया तदैव तद्गर्भतलान्निरेयुषा महात्विषा यक्षयुगेन तत्क्षणाद् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमाद् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवदङ्घ्रिमागतौ गदौ वृणानौ खलु भक्तिमुत्तमा तदस्तरुद्धारण दारुणारवप्रकम्बि सम्पादिनि गोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिणन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतो बदार्पको हरे प्रभावात् अपरीक्षितोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।